हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 51तमं दिनम्। अस्य एकवारं गतकक्षायाः पुनर्स्मरणं। 4 सूत्राणि वयं दृष्टवन्तः। ससदृशोरुः खरवसानयो विसर्जनीयः, विसर्जनीयस्य सः, कुप्वोः खपौ च। अत्र गतासु तिसृषु कक्षासु अस्माभिः विसर्गसन्धिप्रकरणं पठ्यमानं वर्तते। तत्र परिचयः एव अस्माभिः दृष्टः एतावत्पर्यन्तं, तथा 4 सूत्राणि। अत्र एतेषु सूत्रेषु अत्र ससदृशोरुः इत्येतत् एकमेव सूत्रं, नूतनं सूत्रम्। अन्यानि 3 सूत्राणि तत्र हल् सन्धिप्रकरणे एव अस्माभिः दृष्टानि। अतः एतावत्पर्यन्तं विसर्गसन्धेः परिचयः एव अस्माभिः ज्ञातः। इतः परं यानि सूत्राणि अस्माभिः अधीयन्ते तानि वस्तुतः लघुसिद्धान्तकौमुद्यां विसर्गसन्धिप्रकरणे सन्ति इति ज्ञेयम्। अतः एकवारं पुनः स्मरामः। तत्र प्रक्रिया तु इयं भवति, सकारादेव प्रक्रिया आरभ्यते इति ज्ञातं। पुनः तत्र सर्वदा प्रथमं सोपानं तु ससदृशोरुः इत्यनेन सकारस्य ऋत्वम् इति प्रथमं सोपानं। ततः त्रिधा तस्य परिणामः भवितुम् अर्हति। एकत्र ऋत्वस्य ऋ इत्यस्य उकारः वा अन्यथा यकारः वा अथवा तत्र लोपे कृते रेपः वा अवशिष्यते इति ज्ञातं। पुनः यकारस्य विकल्पेन तस्य लोपः कदाचित् भवति, तथा रेपस्य अपि कदाचित् विकल्पेन वा नियमानुसारं वा तत्र लोपः भवति दृष्टं। पुनः रेफात् पुनः खरवसानयो विसर्जनीयः इत्यनेन विसर्गादेशः। पुनः विसर्गस्य पुनः तत्र चतुर्धा तत्र भेदः भवितुम् अर्हति। सकारादेशः विसर्जनीयस्य सः इत्यनेन, पुनः शर्परे विसर्जनीयः तथा वाशरि इत्येताभ्यां तत्र पुनः विसर्गस्य स्थाने विसर्गादेशः। पुनः कुप्वोः खपौ च इत्यनेन जिह्वामूलीयः उपध्मानीयः च भवतः इति ज्ञातम्। अत्र विशेषः कः इति चेत् सर्वदा खर् वर्णः यत्र भवति अग्रे, तदानीं साक्षात् खरवसानयो विसर्जनीयः इत्यावत्पर्यन्तं प्रायशः सर्वदा गच्छेत् प्रक्रिया। ततः परं तत्र विसर्गस्थाने तत्र प्रक्रिया समाप्यते वा, ततः परं इत्येतेषु कश्चन आदेशः भवति वा, तद् नियमानुसारं भवति इति दृष्टम्। इदानीं ससदृशोरुः खरवसानयो विसर्जनीयः, विसर्जनीयस्य सः, कुप्वोः खपौ च, एतानि सूत्राणि समाप्तानि। अद्य वयं शर्परे विसर्जनीयः वाशरि एतत् सूत्रद्वयं पठामः। तथा यदि समयः भवति चेत् अन्यानि सूत्राणि अपि पठिष्यामः। पुनः 3 सूत्राणि तद् विशेषतः प्रमुखतया तत्र केषाञ्चन शब्दानां विशेषरूपसिद्ध्यर्थं तत्र 3 सूत्राणि सन्ति इत्यपि दृष्टम्। इदानीं ससदृशोरुः सर्वदा प्रथमं सोपानम् एतदेव भवति। यदि प्रक्रियायाम् आरम्भे सकारः भवति, तत्र ससदृशोरुः इत्यनेन अवश्यं कार्यं तत्र भवति इति ज्ञातव्यम्। अतः रामस् इत्यत्र रामरु इत्येतत् परिणामः तु तेन एव भवति, ससदृशोरुः इत्यनेन भवति इति ज्ञातव्यम्। अनन्तरं खरवसानयो विसर्जनीयः, यदि विसर्गात् परं खर् वर्णः भवति चेत् तदानीम् अवश्यं तत्र रेपस्य विसर्गादेशः भवति। अतः रामर् इत्यतः रामः इति रूपं सिद्ध्यति। पुनः तत्र पुनर् इत्येतत् शब्दमपि दृष्टवन्तः। तत्र पुनर् इत्येतत् रेफान्तम् अव्ययम्, अतः सकारात् प्रक्रिया नारभ्यते, तत्र रेफात् प्रक्रिया आरभ्यते। ततः खरवसानयो विसर्जनीयः इत्यनेन पुनः इति रूपम्। अग्रे विसर्जनीयस्य सः इत्यत्र खरवसानयो विसर्जनीयः इत्यनेन लब्धस्य अथवा कृतस्य विसर्गस्य पुनः सकारादेशः भवति खर् वर्णे परे। अत्र खर् वर्णे परे पुनः तस्य सकारादेशः भवति।
यथा स्थानं तत्र ष्टुत्वसन्धिः वा ष्टुत्वसन्धिः वा भवितुम् अर्हति इति ज्ञातव्यम्। अत्र विशेषः कश्चन वर्तते, तद् ज्ञातव्यं। किमर्थं किम् इति चेत् अत्र विसर्जनीयस्य सः इत्यत्र खर् वर्णे परे यत्र विसर्गः भवति तत्र विसर्गस्य सकारादेशः इति उच्यते। अत्र खरवसानयो विसर्जनीयः इति पश्यामः चेत् खर् वर्णे परे यत्र रेपः अस्ति तस्य विसर्गादेशः तत्र भवति। प्रायशः अत्र साक्षात् एकमेव सोपानं भवितुम् अर्हति। यदा खर् वर्णे परे रेपः भवति चेत् रेपस्य सकारादेशः इत्येवम् एकमेव साक्षात् एकमेव सोपानं तत्र भवितुम् अर्हति। तथापि किमर्थम् अत्र सोपानद्वयम् इति पृच्छामश्चेत् अत्र पश्यामः चेत् विसर्जनीयस्य सः इत्यत्र यद् निमित्तम् अस्ति तदेव निमित्तं खरवसानयो विसर्जनीयः इत्यत्रापि अस्ति। इत्युक्ते सर्वस्मिन्नपि कर्वर्णे परे विसर्गादेशः तथा सकारादेशः अपि भवति। अतः निमित्ते भेदः नास्ति। तथापि तत्र सोपानद्वयम् आश्रितं। किमर्थम् इति चेत् तत्र विसर्जनीयस्य सः इत्येतत् तु औत्सर्गिकसूत्रं भवति, परन्तु अन्य तस्य औत्सर्गिकसूत्रस्य अपवादसूत्राणि अपि सन्ति। तथा अपवादसूत्राणि सन्ति इति कारणेन तेषु अपवादसूत्रेषु कानिचन सूत्राणि वैकल्पिकानि भवन्ति। तदानीं तत्र विसर्गादेशः आवश्यकः इति कारणेन तत्र सोपानद्वयम् आश्रितम्। So if you are not able to follow it, it's okay. But the question here is for Kharvasaniya Visarjaniya and Visarjaniyasya Saha, the conditions are same. If Kharvarna follows Refa to Visarga, again the Kharvarna follows Visarga to Sakara. So then why we need to have intermediate step called Visarga? We can directly make Refa to Sakara. If Karvarna follows after Refa, make Refa to Sakara. That will work for everything. But that's not the case. The reason is, first reason is, there are Prakriyas which stop at the Visarga. So it doesn't go in any of these paths. For example, Khar Avasanayor Visarjaniyaha. Atra Khar Varne Pare, Avasana Varne Pare cha Visargadashaha. Punaha Khar Varne Pare Boche, Tatra Visarjaniyasya Saha. That's a full enveloping sutram that comes in. But if there is a Avasanam, then its Prakriya stops at the Visarga. So for that purpose, we need two steps. First step is to make it to Visarga, then from Visarga to Sakara. And other reason is, even if Visarjaniyasya Saha is a complete covering sutra for entire Khar Varnas, there are Apavada Sutrams. Okay, and those few of those Apavada Sutrams are optional. So optional means either they will prescribe one of these. For example, Kapo, if you take Jihva Muliyaha or Upadhvaniyaha. So they are optional forms. Okay, so either it can get Jihva Muliya or the Visarga again. So again, for that purpose, there is a Visarga in the middle. So if you make everything as Refa to Sakara, and from Sakara, then the Jihva Muliya or Upadhvaniya cannot happen. Or you have to make from Sakara to Jihva Muliya, Sakara to Visarga Adesha, Upadhvaniya, and Visarga cannot happen optionally. So just to address all those issues, the Visarga is brought in the middle. I think there was a question why Visarga is in the middle. I'm not sure. There was a question in the chat. So for them, I'm answering. Okay, hope this is clear. So idea here is that if there is a Avasana, the Prakriya stops at Visarga. Like Ramaha eva asti shabdaha. Tataha param kimapi nasti atva tataha param samhita eva nasti avasanam asti iti chintayamaha. Tadanim Ramas, Ramaru, Ramar, Ramaha. Tavateva Prakriya. Tataha param Prakriya na gachet. Yadi Ramaha tishtati bhavati, Ramaha plus tishtati. Tatra Visarjaniyasya Saha ityenena punaha Sakaradesha bhavati. तत्रापि खर्वर्णे परे यद्यपि सकारादेशः भवति पुनः तस्य
औत्सर्गिकसूत्रस्य अपवादसूत्राणि सन्ति तेषु कानिचन सूत्राणि विकल्पेन भवन्ति यथा कुपोः कपौ च. So this must be remembered. So kupoho kapo is a optional sutram. If any Ramaha khadati, if you take, so Ramaha plus Kharvarna, you can either as these only this path is applicable. It can go only in this particular path, and this Jihva Muliya path is an optional path because the kupoho kapo sutram is the optional sutram. It's the Vyaksha or it's the Vaktuhu Icha. So if speaker intended to go in this path, he can go and make a Jihva Muliya and pronounce it. Or if as this it is optional, he can skip that and he can stop the Prakriyat Visarga. So it will be Ramaha Khadati. Okay, so to make such there and the Kupoho Kapocha is again an optional. It's an Apavada Sutram for Visarjaniyasya Saha because Visarjaniyasya Saha is for all Kharvarnas. Out of those Kharvarnas, Kakha, Papha, only these four Varnas have some special transformation from Visarga to something else. So that's why it is an Apavada for Visarjaniyasya Saha. And that Apavada is an optional Apavada. That means optionally that Visarga can get into Jihva Muliya or Upadhmaniya. Else it will stay as a Visarga. Okay, so you cannot think that, okay, Visarjaniyasya Saha covers for all the Kharvarnas and Kupoho Kapocha, if that doesn't apply, it's optional. If that doesn't apply, the Sakaradasha will come there. That's not the case. It's a complete Apavada Sutram. If Kakha Papha is there, either it will become Jihva Muliya or Upadhmaniya or it will stay as a Visarga. अस्तु, धन्यवादः. वयं पुनः अग्रिमकक्षायां मिलिष्यामः.